अध विष्णुः सभामज्जे तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशि स्तोतुमिच्छामि ब्रह्म ज्योतिःसनातनं नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेशम् ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपं वायुतुल्यञ्च निर्लिप्तम् चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकादकौ वरं वरेण्यं वरदौ वरदानामपि सिद्धं सिद्धिस्वरूपं च सिद्धिदौ सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणा मज्कुरं च तदाश्रेयं स्त्रीपुं नपुंसकानां च रूपमेतदतीन्द्रियं सर्वाद्यामग्रपूज्यञ्च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्मा निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परम् त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि नक्षमः पञ्चवक्त्रश्च नक्षमश्चतुरानः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ सक्ता चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीषसुरसंसदि सुरे च सुरैः सार्धं विररामरमापतिः इदं विष्णुकृतं स्तोत्रम् गणेशच्चय पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेशसततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकं तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्व च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत्तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च चा, शस्यत्सम्यग् विवर्धनम् स्थिरा भवेद् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् पलं चापि च तीर्थानां यज्ञानां यद्भवे ध्रुवं महतां श्रीगणेशप्रसादतः अध विष्णुः संपूज्य तं सम्पूज्य पराय तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशि स्तोतुमिच्छामि ब्रह्मज्योतिःसनातनं नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेश ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपं वायुतुल्यञ्च निर्लिप्तम् साक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकौ वरं वरेण्यं वरदौ वरदानामपि सिद्धं सिद्धिस्वरूपं च सिद्धिदौ सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणा मज्कुरञ्च तदाश्रेयं स्त्रीपुन्नपुंसकानां च रूपमेतदतीन्द्रियं सर्वाद्यामग्रपूज्यञ्च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्मा निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परम् त्वां नन्तः सहस्रवदनैरपि नक्षमः पञ्चवक्त्रश्च न क्षमश्चतुरानः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न सक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीषसुरसंसदि सुरे च सुरैः सार्धं विररामरमापतिः इदं विष्णुकृतं स्तोत्रम् गणेशच्चयः सायं प्रातश्च मध्याह्ने भक्तियुक्तः तद्विघ्ननाशं कुरुते विघ्नेशसततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकं तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्व च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत् ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च चा, शस्यत्सम्यग् विवर्धनम् स्थिरा भवेद् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनं सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवे ध्रुवं महतां सर्वदानानां श्रीगणेशप्रसादतः अध विष्णुः सभामज्जे तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशि स्तोतुमिच्छामि ब्रह्म ज्योतिःसनातनं नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुम् सर्वस्वरूपं सर्वेशम् ज्ञानराशिस्वरूपीणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपं वायुतुल्यञ्च निर्लिप्तम् चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकादकौ वरं वरेण्यं वरदौ वरदानामपि सिद्धं सिद्धिस्वरूपं च सिद्धिदौ सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यञ्च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणा मज्कुरं च तदाश्रेयं स्त्रीपुन्नपुंसकानां च रूपमेतदतीन्द्रियं सर्वाद्यामग्रपूज्यञ्च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्मा निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परम् त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि नक्षमः पञ्चवक्त्रश्च न क्षमश्चतुरानः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न सक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीषसुरसंसदि सुरे च सुरैः सार्धं विररामरमापतिः इदं विष्णुकृतं स्तोत्रम् गणेशच्चय पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेशसततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकं तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्व च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत्तस्य ग्रहपीडा च दारुणा भवेद् विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च चा, शस्यत्सम्यग् विवर्धनम् स्थिरा भवेद् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवे महतां श्रीगणेशप्रसादतः अध विष्णुः संपूज्य तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशि स्तोतुमिच्छामि ब्रह्मज्योतिःसनातनं नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुम् सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपं वायुतुल्यञ्च निर्लिप्तम् साक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकानकौ वरं वरेण्यं वरदौ वरदानामपि सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणा मज्कुरञ्च तदाश्रेयं स्त्रीपुन्नपुंसकानां च रूपमेतदतीन्द्रियं सर्वाद्यामग्रपूज्यञ्च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्मा निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परम् त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि नक्षमः पञ्चवक्त्रश्च नक्षमच्चतुरानः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न सक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीषसुरसंसदि सुरे च सुरैः सार्धं विररामरमापतिः इदं विष्णुकृतं स्तोत्रम् गणेशच्चय पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेशसततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकं तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्व दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत् तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च चा, शस्यत्सम्यग् विवर्धनम् स्थिरा भवे गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवे ध्रुवं महतां सर्वदानानां श्रीगणेशप्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे तृतीये गणपतिखण्डे श्रीविष्णुकृतं गणेशस्तोत्रं सम्पूर्णम्